हरिः ओम्। ओम यां मेधां देवगणाः पितरश्चोपासते तया माम् अद्य मेधयाग्ने मेधाविनं कुरु। गुरु ब्रह्मा गुरु विष्णु गुरुरेव महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। नीलाचल निवासाय नित्याय परमात्मने बलभद्र सुभद्राभ्यां जगन्नाथाय ते नमः। सदाशिव समारंभं शंकराचार्य मध्यमम् अस्मदाचार्य पर्यन्तां वन्दे गुरु परम्परां। परम सम्माननीयाः व्यासश्री परिवारस्य महामान्याः सदस्याः भवतां साक्षात् साहाय्येन विदुषां च कृपाकटाक्षेण शारदाम्बिकायाः भगवत्याः सरस्वत्याः आशीर्वादेन व्यासश्री परिवारस्य ज्ञानयात्रा प्रचलिता अस्ति। अद्य आश्रमे अस्माकं प्रार्थनाम् अंगीकृत्य एव द्वितीय व्याख्यानं प्रदातुं समागताः सन्ति आचार्य चक्रधर कर महोदयाः। वास्तुपुरुषीय शरीर निर्माणे वैशिष्ट्यं वा विवेचनम्। अतः वास्तुपुरुषस्य शरीर ज्ञानं यदा भवति तदा तु कुत्र कः दोषः कः तावत् गुणः तस्मिन् विषये चर्चा भविष्यति। एतदर्थं गतदिवसे अस्माभिः यथा चर्चिता तथैव अत्र अद्यैव चर्चायाः पुनश्च द्वितीयं पृष्ठमेव उद्घाटयिष्यन्ति आचार्याः। अस्माकं गुरुवराः प्रमोदचन्द्र मिश्रवर्याः एव सन्ति, स्वागतं करिष्यन्ति। दुर्गाशरणमूर्थ महोदयाः एव सन्ति, निर्विघ्नमेव अस्माकं कार्यक्रमं परिकल्पयिष्यन्ति। नारायण लमोदरी महोदयः विश्वनाथ महातो दिल्लीतः अस्माभिः सह संयुक्तः अस्ति। अस्तु, प्रायः सद्य सरस्वती पूजा वर्तते, तदर्थं किञ्चित् न्यूना संख्या दृश्यते, तथापि आगमिष्यन्ति। यदि तोर डाक सुने के नारे एकला चलो रे। अस्तु, इदानीं यदि न सन्ति तथापि यूट्यूब मध्ये समागमिष्यन्ति। एतदर्थं भगवत्याः सरस्वत्याः सेवया वयं तावत् इदानीं कार्यं करिष्यामः। दुर्गाशरणरथ महोदयाः सम्प्रार्थ्यन्ते। तो आभासी माध्यमेन अद्य अस्माकम् ओपन एयर क्लासरूम मध्ये एव क्लास भविष्यति। तत्र दुर्गाशरणरथ महोदयाः वैदिक मन्त्रेण एव कार्यक्रमम् उद्घाटयन्तु। श्री गुरुभ्यो नमः। हरिः ओम्। प्रणो यत्सत्वर्यमा प्रपूषा प्रसरस्वती प्रवाग्देवी ददातु नः। पावकानः सरस्वती वाजेभिर्वाजिनीवती यज्ञं वष्टुधियासुः चोदयित्री सोनृतानां चेतन्ति सुमतीनां यज्ञं दधे सरस्वती महो अर्णस्य आजति। हरिः ओम्। प्रशांत मौला महोदय संप्रार्थने कार्यक्रम अग्रे सारयन्तु। नीलाचल निवासाय नित्याय परमात्मने बलभद्र सुभद्राभ्यां जगन्नाथाय ते नमः। वैमान्यः महर्षि व्यासदेव राष्ट्रीय प्राच्य विद्या गवेषणा केंद्र पक्षतः समायोजितायाः भारतीय ज्ञान परंपरा इति कार्यक्रमस्य सभापतयः अस्माकं समेषां गुरवः भारतमातुः योग्यपुत्री स्वन्यतमाः वाग्मिनः आचार्यः हरिकृष्ण सत्पथि महोदयाः, येषाम् अनुप्रेरणया येषाम् आशीर्वादेन अयं कार्यक्रमः प्रचलति ते भवन्ति अस्माकं समेषां गुरुकल्पाः सत्पथि महोदयाः। कार्यक्रमस्य प्रारम्भे तेषां चरणकमलयोः प्रणतिततिः विनिवेदयामि। पुनश्च अपरे ये भवन्ति अस्माकम् आचार्याः विद्वत्तल्लजाः कविकोकिलाः नैकेषु शास्त्रेषु कुतभुरि परिश्रमाः आचार्याः प्रमोदचन्द्र मिश्र महोदयाः साक्षात् सरस्वती जेषां कंठे विराजते ते अत्र उपस्थिताः सन्ति। अत्र उपस्थितेभ्यः सर्वेभ्यः ते स्वागत श्लोक माध्यमेन कविता माध्यमेन स्वागतं कुर्वन्ति।
इति हेतोः तेषामपि कार्यक्रमस्य प्रारम्भे अहं स्वागतं करोमि, तेषां चरणवन्दनं करोमि। भवन्तः जानन्ति अस्य कार्यक्रमस्य ये भवन्ति समन्वयकाः, वस्तुतः ते भवन्ति छात्रवत्सलाः। इदानीं वयं पश्यामः ते कथं छात्राणां कृते, छात्रा यदि कक्षायां पठितुं न इच्छन्ति, यत्र ते तिष्ठन्ति, यत्र ते उषित्वा वार्तालापादिकं कुर्वन्ति, तत्र तेषां कृते महोदयैः व्यवस्था विहिता। अहम् इदानीं दृष्टवान्, तत्र मुक्त स्वाध्याय एवं प्रकार किं तत्र वर्तते, यत्र यस्मिन् विषये ते पठन्ति तत् सर्वं चित्रमाध्यमेन, रेखाचित्रमाध्यमेन तत्र सङ्कलिताः सन्ति। ते वार्तालापमाध्यमेन मुक्ताकाशसैनिकगृहम् इति ते तत्र निर्मितवन्तः। अस्मात् प्रतीयते ते छात्राणाम् उपकारार्थं कथं दत्तप्राणाः सन्ति। अस्तु, कार्यक्रमस्य प्रारम्भे तेषामपि अहम् अत्र स्वागतं करोमि। वस्तुतः तेषां चेष्टया अयं कार्यक्रमः प्रचलति, सर्वे भवन्तः जानन्ति। पुनश्च अस्य कार्यक्रमस्य निर्विघ्न परिसमाप्त्यर्थं प्रतिरविवासरं शृङ्गेरी प्रदेशतः ये वैदिकमङ्गलाचरणं कुर्वन्ति ते भवन्ति अस्माकं अनुजकल्पाः दुर्गाशरणरथमहोदयाः, तेषामपि अत्र अहम् अभिनन्दामि। पुनश्च अस्य कार्यक्रमस्य अद्य ये भवन्ति आधारपुरुषाः, तेषां परिचयस्य आवश्यकता नास्ति, यतोहि इतः पूर्वं गतरविवासरे ते अत्र विषयम् उपस्थापितवन्तः। ते भवन्ति पुर्याम् अवस्थितस्य सदाशिव परिसरस्य केन्द्रीय संस्कृत विश्वविद्यालयस्य ज्योतिष विद्या शाखायाः आचार्यः चक्रधर करमहोदयाः। ज्योतिष शास्त्रे येषाम् अबाधा गति विद्यते भवन्तः सर्वे जानन्ति। अद्य तेषाम् आलोच्य विषयः वर्तते वास्तुपुरुषीय शरीरतत्त्वानां विवेचनम्। यदा वयं गृहादिकं निर्माणं कुर्मः तदा कश्चन दोषः भवति इति परवर्ती समये वयं ज्ञातुं पारयामः, परन्तु यदि आदौ तस्य दोषस्य निवारणस्य उपायः अस्माभिः ज्ञातव्यः, तर्हि भाविनि काले न कश्चित् दोषः भवेदिति धिया अत्र अस्माकं समन्वयक महोदयाः तान् अत्र आहूतवन्तः। ते अद्य विषयम् उपस्थापयिष्यन्ति वास्तुपुरुषीय शरीरतत्त्वानां विवेचनम् इति हेतोः व्यासश्री परिवारपक्षतः अहं तेषां स्वागतं करोमि, अभिनन्दनं च करोमि। यथा भवन्तः जानन्ति अत्र उपस्थितेभ्यः सर्वेभ्यः स्वागतं व्याहरन्ति अस्माकम् आचार्याः प्रमोदचन्द्र मिश्र महोदयाः। इदानीम् अहम् आचार्यान् अनुरुन्धे ते अत्र उपस्थितेभ्यः सर्वेभ्यः स्वागतं कुर्वन्तु इति। आचार्यः। चतुर्मुखमुखं भोज वनहंसवधुर्मम मानसे राजतं नित्यं सर्वशुक्ला सरस्वती परमवन्दनीयाः व्यासपीठस्य अध्यक्षाः अद्य सभापतयः विश्वविख्याताः विद्वांसः वाग्मिप्रवराः आचार्याः हरे कृष्ण शतपथि महाभागाः उपस्थिताः सर्वे अनुरागिणः विद्वांसः अस्माकं सर्वेषां परमं भागधेयं यदस्माकं भारतवर्षे इदं व्यासाख्यमनुष्ठानं सर्वदा अभिनवं कार्यक्रमम् आयोजयति सर्वान् न केवलं भारतवर्षस्य अपितु कदाचित् विश्वस्य सर्वान् विदुषः एकत्र सम्मेलयति संयोजयति च। अस्यानुष्ठानस्य अपरमिदं वैशिष्ट्यं यत् यथा कालं प्रारभते, प्रायशः सभा निर्दिष्टा भवति अन्यत्र दृश्यते, यथा कालं प्रारम्भः नास्ति। यदि प्रारम्भः नास्ति तदा सर्वेषां विदुषां समयस्य अपचयो भवेत्। एतदर्थम् अनेके विद्वांसः
आदौ एव अंशग्रहणं कृत्वा ततः झटित्येव पलायन्ते यतः तस्य अनुष्ठानस्य कार्यक्रमाः व्यवस्थिताः न सन्ति। किन्तु अस्य व्यासपीठस्य कार्यक्रमः यथाकालं प्रारभते, अभिनवान् विषयान् नीत्वा प्रारभते। अस्माकं सर्वेषां मार्गदर्शकाः वाग्मीश्वराः आचार्याः हरे कृष्ण शतपथि महाभागाः जे अत्र अध्यक्षतां कुर्वन्ति, समग्रे संसारे येषां कीर्तिः परिपूर्णा अस्ति। वयं कार्यक्रमस्य प्रारम्भे तेषां स्वागतं कुर्मः। वाग्मी सुस्वागतं स्वागतमत्र कुर्वे सतां हरे कृष्ण महोदयानाम् एवं भूतानां अध्यक्षवर्याणां वयं निरन्तरं मार्गदर्शनं लब्धुं स्वागतं सुस्वागतं व्याहरामः। पुनश्च अद्य ये आधारपुरुषाः सन्ति श्रीमन्तः चक्रधर करमहोदयाः, ते अद्य वास्तुपुरुषीय शरीर तत्त्वानां विवेचनं विधास्यन्ति। तच्छतः वास्तुपुरुषस्य यत् शरीरमस्ति तस्य स्वरूपं कीदृशमिति ज्ञानं लब्धुं वयं क्षमाः भविष्यामः अस्मिन् कार्यक्रमे। एतदर्थं तेषामपि वयं स्वागतं कुर्मः। श्रीचक्रधर विज्ञानां विदुषाङ्कर शर्मणाम् सादरं स्वागतं कुर्वे व्यासपीठे मनोहरे व्यासश्री ज्ञानमण्डपे। अयं भवति ज्ञानमण्डपः। सर्वथा सर्वे संयुक्ताः भवन्ति, विद्वांसः विद्यार्थिनः विद्यार्थिन्यश्च। परन्तु एवं भूतं कार्यक्रमं जे स्वकीय प्राणव्ययेन असुव्ययेनापि वसुव्ययेन समायोजयन्ति ते भवन्ति समन्वयक महोदयाः बुद्धेश्वर षडङ्गिनः। वयं तेषां स्वागतं कुर्मः। समन्वयक विज्ञानां बुद्धेश्वर षडङ्गिनां सादरं स्वागतं कुर्वे व्यासतत्त्वविदां सताम्। एते व्यासतत्त्वं जानन्ति। एतदर्थम् एवं भूतं कार्यक्रमं परिचालयन्ति। तेषां वयं स्वागतं कुर्मः। अत्र संयोजक पदे सन्ति प्रशांत कुमार महला महाभागाः। तेषां संयोजनेन सर्वे तृप्ताः सन्ति, अतः तेषां वयं स्वागतं कुर्मः। संयोजक पदे स्थित्वा जे सदा चित्ततोषकाः सस्नेहं स्वागतं तेषां प्रसन्ताभिदधीमताम्। एवं भूतानां विद्वद्वराणां वयं स्वागतं कुर्मः। न केवलं एतत्, अपितु वयं पश्यामः सर्वदा कार्यक्रमस्य प्रारम्भे शृङ्गेरीतः दुर्गासनरथमहोदयाः यत् मङ्गलाचरणं कुर्वन्ति, आदौ वेदध्वनिं श्रोतुम् अपूर्वः सुयोगः तैरेव प्रदीयते। अस्माकं समन्वयकवर्याः तादृशान् विद्वद्धौरेयान् अत्र संयोजयन्ति, येषां संयोजनमात्रेण समग्रस्य देशस्य अपूर्वा काचित् सम्पत्तिः सुरक्षिता तिष्ठति। तथा भवन्ति दुर्गासनरथमहोदयाः, तेषामपि वयं स्वागतं कुर्मः। श्रीदुर्गाशरणाख्यानां रथानां वेदधीमतां सादरं स्वागतं कुर्वे व्यासपीठे मनोहरे। सर्वेषां स्वागतं जातं, परन्तु एवं केचित् महोदयाः सन्ति येषां नामग्रहणम् अस्माभिः अवश्यं कर्तव्यं। ते भवन्ति निदेशकाः उमाकान्त पंडा महोदयाः। अस्यानुष्ठानस्य मूलबीज प्रदातारः उमाकान्त पंडा महोदयाः। अन्ते ते एव शान्तिपाठं कुर्वन्ति। तेषां विद्वद्वराणां वयम् अत्र स्वागतं कुर्मः। उमाकान्ताभिधानानां
पंडानां शुद्धचेतसां सादरं स्वागतं कुर्वे व्यासपीठे बुधान्विते एवं भूतः अनुष्ठान विशेषः व्यासश्री नामकः तत्र उपस्थिताः भवन्ति ये विद्वांसः तेषां सर्वेषां वयं स्वागतं कुर्मः न केवलं विदुषां अपि तु विद्यार्थिनाम् उपस्थितानां विदुषां समेषां विद्यार्थिनां तत्त्वकथारतानां सुस्वागतं स्वागतमत्र कुर्वे श्रीव्यासपीठे बुधराजपूर्णे बुधमंडल मंडिते अस्मिन् व्यासपीठे सर्वेषां स्वागतं सुस्वागतं जयतु भारतं जयतु संस्कृतम्। वयं कृतकृत्याः आचार्याः भवतां चरणकमलयोः पुनः एकवारं प्रणतिततिः विनिवेदयामि। अस्तु तर्हि वयम् अग्रे सराम। मन्ये अद्य अस्माकं सभापतयः कार्यव्यस्ताः सन्ति, अत्र अस्माभिः सह संयोजिताः न सन्ति। ते अन्यत्र सन्ति, इदानीं कालान्तरे आगमिष्यन्ति। इदानीं चक्रधर करैव महोदयः अग्रे सारयन्तु। अस्तु, यदा ते अत्र संयोजिताः भविष्यन्ति तेषाम् आशीर्वचनं वयं सर्वे स्वीकुर्मः। इदानीं प्रकृतम् अनुसरामः। इदानीम् अहम् अनुरुन्धे अस्माकम् आधारपुरुषान् प्रोफेसर चक्रधर कर महोदयान् ते तेषां विषयम् उपस्थापयन्तु इति। आचार्य। सन्नो मित्रः संवरुणः सन्नो भवत्तर्यमाम् सन्न इन्द्रो बृहस्पतिः सन्नो विष्णुरुक्रमः। नमो ब्रह्माणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्माशे त्वमेव प्रत्यक्षं ब्रह्मा वदिष्यामि ऋतं वादिष्यामि सत्यं वादिष्यामि तन्मामावतु तद्भक्तानामवतु अवतु माम् अवतु वक्तारम्। ओम शांति शांति शांति। हरे ओम। सर्वेभ्यो नमो नमः। अत्र व्यासश्री परिवार पक्षतः अत्र समुपस्थितेभ्यः गुरुवर्येभ्यः मित्रेभ्यः बान्धवेभ्यः सर्वेभ्यः सभक्तिकं प्रणमाञ्जलि विहाय वास्तुपुरुषस्य शरीरतत्त्वानाम् इति विषय अधिकृत्य किञ्चित् वक्तुम् इच्छामि। वस्तुतः भवन्तः इतः पूर्वं वास्तुपुरुषस्य आमूलात् किञ्चित् गतसप्ताहे श्रुतवन्तः। सम्प्रति यथा अस्माकं शरीरं वर्तते तथैव वास्तुपुरुषस्य शरीरमपि विद्यते। कल्पनापि भगवता ब्रह्मणा कृता। अत्र वास्तुपुरुषस्य शरीरतत्त्वानाम् इति विषयं किमर्थं मया अधिकृतं? मया अत्र तस्मिन् विषये अस्मिन् पत्रे मया उच्यते। आदौ किञ्चित् भूमिका उच्चार्य अग्रे सरामः। निरुक्तिकारेण यास्कमुनिनां प्रोक्तं वसुर्वसति निवासकर्मणः, अर्थात् निवासप्रधानम् इदं भारतीय वास्तुशास्त्रम् जीवनोपयोगी विशिष्टशास्त्रम् इति उच्यते। वास्तुशब्दोऽयं निवासार्थकस्य वस् धातोः तुण् प्रत्ययेन निष्पद्यते। शास्त्रमिदम् अथर्ववेदस्योपवेदः स्थापत्यरूपे वेदरूपेण सुप्रसिद्धः अस्ति। अपि च षट्सु वेदांगेषु ज्योतिषशास्त्रस्य अंतर्गतः अस्ति इति। ज्योतिषशास्त्रं सिद्धान्त संहिता होराभेदैः त्रिविधं विख्यातम् इति
भवन्तः जानन्ति। एतेषु त्रिषु स्कन्धेषु शास्त्रमिदं संहितास्कन्धस्य अन्तर्गतो अस्ति इति। परन्तु अस्य अथर्ववेदस्य उपवेद वास्तु वेदः इति उच्यते, यत् अस्य स्थापत्यवेदस्य अधिष्ठातृदेवः वास्तुदेवः अस्ति, यस्योपरि लोकपालसहिताः सर्वे देवाः प्रतिष्ठिताः भवन्ति। वास्तुदेवोऽयं समेषां प्राणिनां स्वात्मरक्षणं करोति, सुखं शान्तिं च विदधाति। अतएव देवोऽयं सर्वत्र भूमेरधिष्ठातृदेवरूपेण विख्यातः पूजितश्च उक्तमपि ऋग्वेदसंहितायाम्। वस्तुस्पते प्रतिजानि यस्मान् स्वावेशो अनामीभो भवानः यत्त्वेमः प्रतितन्नो सस्वस्सनो भवद्विपदेशं चतुष्पदे। अत्र वास्तुदेवस्य यत् मया भगवता ब्रह्मणः निगदिता तस्मिन् विषये अपि अत्र कस्यां तिथौ कस्मिन् मासे इति विश्वकर्मणा अपि प्रतिपादितं, तस्मिन् विषये किञ्चित् वक्तुम् इच्छामि। वास्तु शास्त्रानुसारम् अस्य वास्तुपुरुषस्योत्पत्ति भाद्रवमासे कृष्णपक्षस्य तृतीयायाम् शनिवासरे कृतिका नक्षत्रे व्यतिपातयोगे विष्टिसंज्ञककरणे कुलिकवेलायां च अभूत्। उच्यते तमेव वास्तुपुरुषं ब्रह्मा समसृजत् प्रभुः कृष्णपक्षे तृतीयायां मासी भाद्रपदे तथा शनिवारे भवेज्जन्म नक्षत्र कृतिकासु च योगस्तस्य व्यतिपातः करणं विष्टिसंज्ञकम् भद्रान्तस्य व्यतिपातः करणं विष्टिसंज्ञकं भद्रान्तरे भवेज्जन्म कुलिकेतु तथैव च। तथा वास्तुपुरुषस्य उत्पत्ति जातः अनन्तरं किं जातम् इति अत्रापि भगवता निगदितम्। तस्योत्पन्ना अनन्तरं सा भीषण शब्दं कृत्वा ब्रह्माणम् अप्रार्थयत्। क्रोशमानं महाशब्दं ब्रह्माणं समुपद्यत चराचरमिदं सर्वं त्वया सृष्टं जगत्प्रभो विनापराधेन च मां पीडयन्ति च सुरा भ्रशम्। वस्तुतः यदा वास्तुपुरुषस्य विराट पुरुष अजायत तस्मिन् विषये मया निगदितं गतसप्ताहे, अपि च सम्प्रति किञ्चिदपि वक्तुम् इच्छामि। अस्य वास्तुपुरुषस्य प्रादुर्भाव विषये एका कथा लभ्यते, यत् पुरातनकाले सत्ययुगस्य प्रारम्भसमये स्वशरीरेण पृथिव्याम् आकाश व्याप्य कश्चन विराट पुरुषः अजायत। अस्य यस्य मुखम् अत्यन्तं विकरालम् आसीत्, तं दृष्ट्वा सकलाः सुराः चकिताः विस्मयगताश्च। अनन्तरं ते देवाः सहसा स्वहस्तैः तं विराट पुरुषं स्वीकृत्य पृथिव्योपरि अधोमुखं कारयित्वा प्रतिष्ठापितवन्तः। तदा यः देवः तस्य विराट पुरुषस्य यदङ्गं गृहीतं सः तत्रैव अवशत्। तस्य विराट पुरुषस्य ब्रह्मणा वास्तुपुरुषेति संज्ञा प्रदत्ता। वास्तुदेवस्य उत्पत्ति अनन्तरं देवाः पीडिताः, तदर्थं सः वास्तुपुरुषः ब्रह्माणम् अप्रार्थयत्। तदनन्तरं पुनः किं जातं न वास्तुपुरुषस्य प्रार्थना निशम्य ब्रह्मदेवः श्रद्धया तस्मै वरं दत्त्वा अवदत्, भो वास्तुपुरुषः प्रसन्नो भवतु, भवतः हिताय सर्वं करिष्यामि। उच्यते वरं तस्मै ददो प्रीतो ब्रह्मा लोकपितामहः ग्रामे वा नगरे वापि दुर्गे वा पतनेऽपि वा प्रासादे वा प्रपायां च जलोद्याने तथैव च यस्त्वा न पूजयेन्मर्त्यो मोहद्वास्तु नरस्य भो आश्रियं मृत्युमाप्नोति विघ्नस्तस्य पदे पदे वास्तुपूजा अकुर्वाणो स्तव आहारो भविष्यति। भगवता ब्रह्मणा एतावत् निगदितम्। भूम्योपरि यः भी मनुष्यः तव पूजां न कृत्वा यदि प्रासादादि किमपि निर्माणं करोति
तव आहार भविष्यति इति अत्र भगवता ब्रह्मणा प्रतिपादितम्। उच्यते मानव शरीरम् इव वास्तु शरीरस्य शरीरं शिरमुख आदीनि विभिन्नानि अंगानि परिकल्पितानि भवन्ति। वास्तु नरस्य शिरं पूर्वोत्तर ईशान्यकोणे च अधोमुखं विराजते इति प्रायः सर्वैः आचार्यैः स्वीकृतम्। किन्तु आचार्यमयेन किञ्च भिन्नं प्रतिपादितम्। तदनुसारेण वास्तुनरस्य षड्वंशं भवति। एक हृदयं, चतुः शिरं, चत्वारि मर्मस्थलानि कथितानि, तथा तस्य शिरं पूर्वदिशि वर्तते। विश्वकर्मणादि सर्वे प्रायः प्राचीनाचार्याः तत्र विश्वकर्मा अपि च अनन्तरं ये आचार्याः आसन् ते सर्वे ईशान्यदिशि शिरः वर्तते इति प्रतिपादितं, परन्तु अत्र आचार्यमयः पूर्वदिशि वर्तते इति अत्र मयमतम् इति ग्रन्थे प्रतिपादितम्। अनेन प्रकारेण तस्य वास्तुपुरुषस्य शिरसि भगवान् ईशः, कर्णयोदितिः, पर्जन्यः, वामदक्षिणः स्कन्धयोः जया, अदितिजया, गळे आपः, हृदि आपवस्थः, स्तनयोः मरीचि पृथ्वीधरौ संस्थितौ, नाभिर्मध्ये ब्रह्मा, नाभिपृष्ठे सावित्री, कुक्षिमध्ये रुद्रदाशः, श्रोणिमध्ये इन्द्रः, इन्द्रजयश्च, अंगुष्ठाग्रे पितरः, गुल्फे दौवारिकः, कर्पूराग्रे मृगः, अंतरिक्षः, द्वितीयकूर्परे नागः, वामजानौ रोगः, दक्षिणजानौ अग्निदेवः, दक्षिणाभुजे महेन्द्र, आदित्यः, सत्यः, भृषादि देवगणाः सन्ति, वामभुजे मुख्यः भल्लाटः, सोमः, अदितिगणाः सन्ति, वामबाहो सविता, दक्षिणबाहो रुद्रः, वामोरो मित्रः, दक्षिणा विवस्वान्, वामनळके सुग्रीवः, पुष्पदन्तः वसन्ति, पुनश्च असुरः, वरुणः, शोषः, पापयक्ष्मा इति देवाः तत्र उपविशन्ति। पुनः दक्षिणनळके पूषा, वितथः, गृहक्षतः, यमः, गन्धर्वः, भृङ्गराजः स्थिताः सन्ति। पुनश्च बाह्यदेवान् परिचय अपि क्रियते। तत्र ईशोर्धे चरकी, पावकमर्धे विदारिका, नक्षत्रर्धे पूतना, रोगार्धे पापयक्ष्मा तिष्ठति। एवं प्राच्यां पिलिपिच्छां, दक्षिणदिशि जृम्भां, वारुण्यां स्कन्धः, उत्तरदिशि अर्यमा। अनेन बाह्यदेवानां पदविधि नास्ति, अत्र केवलम् एते देवाः पूजां गृह्णन्ति इति अत्र ग्रन्थकारः प्रतिपादयन्ति। अत्र पुनः एते देवाः यत् वास्तुपुरुषस्य संध्यादि तत्र यत् मर्मस्थलानि विद्यन्ते तस्मिन् विषये अपि अत्र अपराजिता पृच्छकारः वदति, अंग संधि सूत्राणि विज्ञाय समस्त पुण्यस्थानानि पूज्यन्ते। अत्र षोडश संधि अष्टांगाः अथ षोडश सूत्रा युक्त वास्तोः पंचक्षेत्राणि भवन्ति। तस्य स्वरूपं पुरुष आकृति एव भवति। वास्तुपुरुषस्य यत् स्वरूपं वर्तते तत् पुरुष आकृति एव भवति इति अत्र प्रतिपादितम्। पुनः वास्तुपुरुषस्य स्वरूप परिकल्पना संपूर्ण निर्धारितस्य भूभागस्य उपरि क्रियते। पुनश्च भूक्षेत्रस्य दिन निर्धारण समये परिमापने पदविन्यास काले च तस्य चित्रणं क्रियते। वास्तु स्वरूपं कल्पते तथा तस्य अंगम् अपि स्वाभाविकतया परिकल्पते। येन प्रकारेण मानव शरीरे शीर्ष, मूर्धा, मुख, तस्य कटि इत्यादि शिरा, अनुशिरा, केशः विविध अवयवाः विराजन्ते, तथैव वास्तुपुरुषस्य विषये अपि तस्य सर्वाणि अंगानि विचार्यन्ते। अत्र वास्तुपुरुषः एकः किन्तु बहुधा परिकल्पितो इति अत्र उच्यते। एक एव पुमानेषु बहुधा परिकल्पितः सर्वस्मिन्नेऽपि संस्थाने विभक्ते परिलक्ष्यते। शरीरं वास्तुपुरुषस्य गुणदोषो भवति यत् मुखं मूर्धा तथा श्रोत्रे अष्टोदरे क्रमात्, वक्षः, कण्ठः, स्तनो, नाभिर्मेढ्रमुष्टो तथा गुदं, बाहो प्रवाहो पाणि च स्फिग्जङ्घं पदद्वयम् कल्पयेत् देवमेतेन श भवेत् पुरुषाकृतिः। एवं अत्र समराङ्गण सूत्रधारे अपि अत्र आचार्येण प्रतिपादितम्। पुनः वास्तुनरस्य शरीरे वंशानुवंश, मर्म, उपमर्म, संध्यः, अनुसन्धयः कल्पिताः सन्ति। शिराः कर्णगताः स्युः तदा नाड्यः कीर्तिताः। एतस्य प्रमाणं
पदस्य षोडशभागसमं भवति। एवमत्र महावंशः कथिताः महावंशपदस्य पंचमभागतुल्यं भवति इति अत्र पुनः ग्रन्थकारः अत्र लिखति। शिरावंशानुवंशाश्च सन्धय सानुसन्धयः मर्मान्यत महावंशा लक्ष्म्यः वास्तु शरीरगः। वास्तु शरीरस्य ये अंगाः सन्ति यत् मर्मस्थलानि विद्यन्ते तस्मिन् विषये वदति। शिरा कर्णगता ये स्युः ता नाड्याः परिकीर्तिताः पदस्य षोडशभागस्तत् प्रमाणं प्रकीर्तितम्। शिराः महावंशोक्तः प्रतिच्चो याम्योदिच्यो च मध्यगो प्रमाणं पंचमो भागः पदस्योदाहृतं तयोः। वास्तु शरीरे समुदिष्टा रेखाः या विद्यन्ते ता सर्वा रेखाः वंशरूपेः विख्याताः। या तिर्यग्गता रेखाः दृश्यन्ते ता अनुवंशाः कीर्तिताः। वंशरेखायां या रेखाः परस्पर संपादाः भवन्ति या रेखाः परस्पर संपादाः भवन्ति ता वंशरेखा नाम्ना अभिधीयते। एवमेव वंशानुवंशा या रेखा पदमध्ये व्यवस्थिताः ता रेखाः उपमर्मा नाम्नाः प्रसिद्धाः। एवमेव उपमर्म पदस्य पूर्वोक्तेषु वंशाष्टकेषु यानि संगमस्थलानि उक्तानि तानि संधिस्थल रूपेण अत्र प्रतिपादितानि सन्ति। पुनरत्र वंशान्तर्गतेषु या संधयः प्रोक्ताः ते अनुसन्धि रूपेण प्रकीर्तिताः। एतेषां संधीनां प्रमाणं बाळाग्रतुल्यं परिचक्षते। अत्र बाळप्रथमम् अनुसन्धीनां प्रमाणम् उदीरितं। तानि मर्मोपमर्मस्थलानि सन्धिस्थलानि च बुद्धिज्ञः मनुज्य कदापि न पीडयेत् इति अत्र वस्तु प्रकरणस्य ये कर्तारः सन्ति ते वदन्ति। वंशास्ते अस्मिन् समुदिष्टारेखायाः स्युः मुखायताः याति मर्मवंशा याता ते अनुवंशाः प्रकीर्तिताः संपादा ये स्युस्तेषां मर्मतत् प्रचक्षते। उपमर्माणि तान्याहुः पदमध्यानि यानि हि भागो अष्टमोदंशो द्वादशः षोडशोऽपि च पदतो मानमिष्टं स्यात् वंशादीना अनुक्रमा। वंशाष्टकस्य या संधिः स संधिरिति कीर्तितः ये पुनः स्यादष्टाङ्गानां प्रोक्तास्ते च अनुसन्धयः। अत्र वंशरज्जुलक्षण विषये पुनश्च ग्रन्थकारः लिखति। अत्र भगवान् विश्वकर्मा प्रथमतः मर्मस्थलानि वर्ण्यन्ते। अत्र 81 पदात्मके वास्तुक्षेत्रे अतिमर्मस्थलानां च चयनम्। आदौ वास्तुमण्डलं निर्माय तत्र बाह्यदेवान् स्वस्वस्थाने संस्थाप्य रेखान् कुर्यात्। वास्तुक्षेत्रे रोगादारभ्य अनिलं यावत् तिर्यग्गता रेखा तत्पितृतो यावत् ततः वितथात् स्वसं यावत् ततः सूत्रं दद्यात्। पुनरत्र मुख्यात् वृषं यावत् ततः जयन्तात् वृषं भङ्गपर्यन्तं ततः अधीतः सुग्रीवः पर्यन्तं सूत्रं प्रसारं कुर्यात्। अनेन प्रकारेण सूत्रनिर्माणेन नवसम्पाताः स्युः। एतानि नवक्षेत्राणि 81 पदात्मकक्षेत्रे वास्तुपुरुषस्य अतिमर्मस्थलानि कथितानि। अत्र उच्यते रोगाद् वायुपितृतो हुतासनं स्वससूत्रमपि वितथात् मुख्यात् भृशं जयन्तः भृङ्गादितेश्च सुग्रीवं ततः सम्पादा नवयेतान्यतिमर्माणि सुप्रतिष्ठानि यस्य पदस्याष्टास्ततो प्रोक्तं मर्म परिमापम्। अत्र आदौ यद् अत्र उच्यते कि वंश किम् अनुवंश किम् सम्पादाः स्थानानि कानि तानि सर्वाणि मया अत्र प्रतिपादितानि। अत्र पुनः एते वदन्ति आचार्येण उपर्युक्त षड्सूत्रकं वंशशब्देन उच्यते। अत्र च वास्तुविभागं पूर्वा परा दक्षिणोत्तरा या रेखा क्रियते सा शिराः कथ्यते। वास्तु एकस्य विस्तीर्ण यावत् परिमित हस्त कथितः तावत् परिमित अंगुलम् एकहस्तं वंशस्य विस्तृतं भवति। एवञ्च वंश विस्तारो अर्थ्या दिनं शिरमानं प्रोक्तम्। एतत् सर्वम् उल्लिखात् पूर्वम् अत्र किञ्चित् चित्रमाध्यमेन बोधयितुम् इच्छामि। अत्र भवन्तः पश्यन्तु यत् गतदिवसे भवन्तः 16 कक्षा विशिष्ट गृहस्य निर्माण विषये अत्र आवासीय वास्तुभूमेः 16 कक्षा विशिष्टः गृहाणां निर्माणं कथं भवति भवन्तः श्रुतवन्तः। तस्मिन् विषये चित्रमाध्यमेन किञ्चित् वक्तुम् इच्छामि। भवन्तः पश्यन्तु अत्र
अत्र पश्यन्तु चित्रद्वारा 16 कक्ष विशिष्ट गृहस्य निर्माणं कथं क्रियते। एतत् चिन्तयन्तु, एतत् वास्तुक्षेत्रं वर्तते। एतत् यत् क्षेत्रम् अस्ति तत् वास्तुक्षेत्रमिति चिन्तनं कृत्वा 81 पदविभागे अत्र 45 देवाः कथम् उपविशन्ति, कथम् अत्र पूजनं क्रियते, अत्र चित्रेण अत्र सम्यक् न दृश्यते कृपया आगच्छति वा? पूर्णतया न दृश्यते। अत्र केन प्रकारेण आगच्छति तत्तु पृष्ठे किमपि भविष्यति। पृष्ठ केमरा कथं क्रियते मया न ज्ञातम्। चिन्तयतु अत्र एवं आगच्छति वा? आपणकर कैमराटा को टिके माने मुहटा तळु करंतु सेटा ऊपर जोटा ब्लैंक टा ऊपरटा हां हां आगच्छति वा? बोर्डटार ऊपर फोकस करंतु। आगच्छति ना बोर्डटा तळे ना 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 बोर्डटा तळे देखा जाउची, ब्लैंक स्पेसटा जोटा लाइट जोडची सेटे देखा जाउची। ओहो संप्रति कैमराटा मुहटा को ना आवरी उठांतो आवरी उठांतो ठीक आछी एतर अल्प आवरी के ऊपर उठांतो ना कैमराटा को। आज्ञा आज्ञा आछी एतर अल्प देखा जाउची, आछी अल्प देखा जाउची माने या पछ कैमरा ऑन करी हबो की? हाँ करी हबो तो सेठी देखंतु गोटे गोल भलिया जोटा अछि सेटा को टच कले ऑटोमेटिक बैक कैमराटा शुरू हे जिवो। କରିଛି गोल भଳି जोटा 30 चिन्ह अछि तो आपनकर कैमराटा ओटी टिके चित्रादि द्वारा बुझिबा चाहूली आसुनी गई। ना ना एथर किंतु कैमराटा एथर बोर्डटा किंतु देखा जाउची। हां हां एथर बोर्डटा ठीक अछि। हां हां अत्र पश्यन्तु 16 कक्ष विशिष्ट गृहस्य निर्माणं कथं क्रियते। एतत् मध्यस्थानं यत् वर्तते तत् ब्रह्मस्थानमिति उच्यते। यत् आङ्गणं मध्ये अस्माकम् उत्कले अपि मध्यस्थाने रिक्तं भवति स्म। अस्माकं प्राचीन भारते तत् मध्यस्थानम् आसीत्, तत्तु रिक्तं भवति। चिन्तयतु यत्र पूर्वदिक् एतत् भवति, पूर्वदिक् एतत् भवति, एतत्तु पश्चिम तो दक्षिण दिक्। अनन्तरम् एतत् आग्नेयकोणः, एतत् ईशान्यकोणः, एवश्च वायव्यकोणः, अपि च तत्र नैऋत्यकोणः। एतत् सम्प्रति यत् उच्यते अत्र गत सप्ताहे आलोच्य विषयः आसीत् पूर्वे श्रीगृहं कार्यम्। अत्र पूर्वे श्रीगृहं निर्माय अत्र आचार्येण निगदितं। श्रीगृहम् इत्युक्ते स्नानगृहं, श्रीगृहं स्नानगृहम् अत्र भवति।
पुनश्च अग्निकोणे महानसम, अग्निकोणे महानसम, दक्षिणे शयनकक्षः, नैऋत्ये आयुध मंदिरम, वायव्ये धन संग्रह गृहम, ईशान्ये पूजा गृहम। एतत्तु उत्तरे द्रव्य संस्थान गृहम। अनेन प्रकारेण पूर्व दक्षिणयोः मध्यवर्ति यत् क्षेत्रं वर्तते यत्र स्नानगृहम् अपि च महानसम् इत्युक्ते यत् पाकशाला वर्तते मध्ये दधिमन्थनगृहस्य निर्माणं क्रियते। दधिमन्थनगृहम् पुनः महानस शयनकक्षयोर्मध्ये अर्थात् अग्निकोणः अपि च दक्षिणयोः मध्यवर्ति यत् रिक्तक्षेत्रं वर्तते अस्मिन् स्थाने घृत मंथन गृहम्, पुनश्च शौचालयः अत्र शयनकक्षा नैऋत्योर्मध्ये भवति। स्टडी रूम इत्युक्ते विद्याभ्यासगृहम्, विद्यागृहम् अत्र निर्माणं भवति पश्चिम नैऋत्योर्मध्ये आयुध मध्ये। पुनः भोजन गृहम्, पश्चिमे भोजन गृहं निर्माणं भवति। पुनः क्रंदन गृहं, क्रंदन इत्युक्ते डिप्रेशन रूम अत्र वायव्य पश्चिमयोर्मध्ये क्रंदन गृहम्। नवदंपतिना गृहम् इत्युक्ते रतिगृहम् अपि च वायव्य उत्तरयोर्मध्ये रतिगृहम्। पुनः औषधकक्षस्य आवश्यकता भवति, तदर्थम् अत्र पूजा द्रव्यस्थानयोर्मध्यवर्ति क्षेत्रे औषधगृहम्। भवन्तः चित्रं सर्वे पश्यन्ति न वा? चित्रम् आगच्छति वा? आगच्छति, परन्तु तत्र फलकं पूर्णरूपेण तत्र आगच्छति, आंशिकरूपेण आगच्छति। लेखः न दृश्यते वा? लेखः दृश्यते। अत्र भवन्तः मध्यस्थानं यद् वर्तते तत् ब्रह्मस्थानम् इति उच्यते। तस्य पूर्वस्यां दिशि स्नानगृहं। भवन्तः चिन्तयतु, प्राचीनकाले शौचालयस्य अपि च स्नानगृहस्य स्थानं भिन्नं भिन्नं भवति स्म। शौचालयस्य पूर्वे किमर्थं भवति? अतः आदौ सूर्यस्य प्रथमकिरणः तत्र विद्यते, पतति। शौचालये अत्र राक्षसस्थाने शौचालयस्य निर्माणं भवति स्म, यत्र निरुति वसति। अनन्तरम् आगच्छति, यतः हि कृषिप्रधान अस्माकं भारतः प्रदेशः आसीत्, तदर्थं दधिमन्थनस्य गृहम् अत्र पूर्व अग्निकोणयोर्मध्ये भवति स्म, तत् पूर्वस्मिन् भागे। अनन्तरं दक्षिण अग्निकोणयोर्मध्ये अत्र घृतस्य मन्थनगृहं भवति निर्माणं। किमर्थम्? अत्र घृतानां तैलं स्टोरमपि तत्र क्रियते। अनन्तरं शयनकक्षा इत्युक्ते बेड्रूम् आगच्छति, अनन्तरं शौचालय, अनन्तरं यत् स्टोर् भवति आयुधानां, यत् फावडा शावळ इत्यादयः भवन्ति कृषिप्रधानक्षेत्रे, तासां स्थापनगृहस्य निर्माणं भवति। अनन्तरं स्टडी रूम् विद्याभ्यासाय तत्र गृहस्य निर्माणं क्रियते। अनन्तरं भवन्तः पश्यन्तु, अत्र यत् अग्निकोणे तत्र रोषयिगृहस्य निर्माणं महारसस्य भवति, परन्तु भोजनकक्षा पश्चिमस्यां दिशि निर्माणं क्रियते। अनन्तरं यत् वास्तुक्षेत्रस्य
एकस्मिन् क्षेत्रे डिप्रेशन रूम भवति यतोहि मानव जीवन सुख दुःखमयं वर्तते कदाचित् सुखं कदाचित् दुःखम् आगच्छति सर्वत्र उपविश्य तत्र सुख दुःखानां तत् अभिव्यक्ति न भवति इति ग्रन्थकारः तदर्थं ग्रन्थकारः किमर्थं वदति यत् सुख दुःखानां यत् आगच्छति प्रत्येकस्मिन् जीवने एकस्मिन् क्षेत्रे एव करणीयः न कि सर्वत्र सर्वेषु क्षेत्रेषु यत् इच्छा तत् उपविश्य दुःखानाम् अभिव्यक्तिः भवति न तदर्थम् एक स्पष्ट रूपेण एक वास्तुक्षेत्रस्य भोजनक्षेत्रस्य अपि च धनसञ्चय वायव्यकोणस्य मध्यवर्ति क्षेत्रे क्रन्दनगृहस्य निर्माणं कृतं तत् कोपभवनमिति रामायणे उच्यते। अनन्तरम् आगच्छति धनसञ्चयगृहं पुनश्च यत् नवदम्पतिगृहं भवति यतोहि रतिक्रिया अस्माकं कामः तृतीयपुरुषार्थः भवति तदर्थं तस्य सम्पादनं सर्वत्र वास्तुक्षेत्रे न भवति तदर्थं तस्मिन् क्षेत्रे एव निर्धारित भूमौ तत् क्रियते तदर्थं रतिगृहम् इति उच्यते। अपरश्च द्रव्यसंस्थान अत्र द्रष्टव्यं वर्तते एवं धनसञ्चयगृहम् अस्ति पुनः द्रव्यस्थापनगृहम् अस्ति पुनश्च स्त्रीगृहम् अस्ति कारणं किम् तदर्थम् अत्र ग्रन्थकारः वदति द्रव्य संस्थान इत्युक्ते स्वर्णरौप्यादि द्रव्याणि भवन्ति तानि संस्थाप्य कुत्र स्थापनीयानि तत्र वायव्य उत्तरस्यां दिशि परन्तु वायव्यकोणे धनसञ्चयगृहमपि लिखितम् अस्ति यत् धनम् आगच्छति पुनः गच्छति स्थिरं न तिष्ठति तद् धनं वायव्यकोणे स्थापनीयम् इति। पुनः औषधकक्षा यतोहि औषधगृहं प्रत्येकस्य गृहस्य कृते अत्यावश्यकं मन्यते तदर्थम् अत्र उत्तर ऐशान्ययोः मध्यवर्ति क्षेत्रे अनन्तरम् आगच्छति स्टोर रूम सर्व वस्तु संग्रह गृहम् अत्र पूर्व ऐशान्ययोः मध्ये वस्तु संग्रह गृहं निर्माणं क्रियते। अनेन प्रकारेण 16 कक्षा विशिष्ट यत् भवन्तः साम्प्रतिके समये शृण्वन्ति यत् एकशाला द्विशाला त्रिशाला यत् वर्तते तत्र प्राचीन काले एकशाला द्विशाला यत् आसीत् साम्प्रतिके समये जनाः वदन्ति 1 BHK 2 BHK 3 BHK 4 BHK इत्यादि वदन्ति परन्तु एतस्य अभिप्रायः किम् अस्ति तत्र तळविधानमपि वर्तते प्राचीन काले तळविधानमपि आसीत् सर्वाणि विषयाणि शास्त्रे तत्र सन्निहितानि सन्ति परन्तु अत्र 16 कक्षा विशिष्ट यत् मया उच्यते अद्य वास्तुपुरुष शरीरस्य शरीरतत्त्वानि अत्र अभिव्यक्ति भवति एवं यत् भवन्तः पश्यन्तु एतत् चित्रं पश्यन्तु अस्मिन् चित्रे 16 कक्षा निर्मितं भवति 16 कक्षा विशिष्ट एकं विशिष्टं गृहम् एतत् सर्वं प्राचीन काले एवं भवति। एतत् शरीरं वास्तु शरीरस्य स्वरूपं वर्तते अस्मिन् वास्तु पुरुषस्य शरीरे ऐशान्य अत्र यत् वर्तते ऐशान्य अत्र ईशः तिष्ठति यत् मया उक्तम् ईशः पर्जन्यः जयन्तः अत्र यदि समय दास्यन्ते तत्र यदि आप लोग समय देंगे तो मैं इसको पूरा लिख के भी बता दूंगा लेकिन आप कह रहे हैं कि आप लोग को दिखाई नहीं दे रहा है नहीं तो मैं सारे लिख के भी आपको बोर्ड में दिखा देता। तो ये क्या है अत्र किम् अस्ति तत्र प्रत्येक देवाः वसन्ति पञ्चचत्वारिंशत् देवाः अत्र वसन्ति ईशः पर्जन्यः जयन्तः सूर्यः सत्यः वृषः अन्तरिक्षश्च पूषा वितथः अत्र श्लोकम् ईशः ईशस्तु पर्जन्य जयन्तेन्द्र सूर्य सत्य वृषो अन्तरिक्षश्च पूषा वितथः बृहत्क्षत यमगन्धर्व भृङ्गराज मृगः पितृदौवारिकः सुग्रीव कुसुमदन्तः मुपत्यसुरः शोषोत पापयक्ष्मा रोग कोणे ततो अहिमुख्यौ च भल्लाट सोमा भुजग तत् अदिति दितिरिति क्रमशः अत्र देवाः वसन्ति। मध्ये यत् अत्र पृष्ठं निर्माणं कृत्वा पुनः निर्माणं कृत्वा अस्मिन् स्थाने अस्मिन् चित्रे यत् सम्पादाः भवन्ति सम्पादः इत्युक्ते किम्
यत् मया वास्तुपुरुषस्य स्वरूप शरीरं यत् मया उक्तम्। वास्तुपुरुषस्य यत् शरीरं वर्तते चिन्तयतु, एकाशीति यत् वास्तुमण्डलं निर्माणं कृत्वा पण्डिताः पूजनं कुर्वन्ति, तत् वास्तुपुरुषस्य स्वरूपं शरीरम् एतावत् भवति। बोर्ड मध्ये अत्र मया वास्तुपुरुषस्य यत् सम्पादः शरीरम् अत्र मया चित्रेण लिखितम्। एतद् ग्रन्थमत् इस पुस्तकं पश्यन्तु भवन्तः, दृश्यते वा? न न न दृश्यते किमपि, भवतः चित्रं केवलं दृश्यते। ओहो, ये जो चित्र आप देख रहे हैं, मेरी पुस्तक है, ये वास्तु का वास्तु पुरुषस्य स्वरूपं वर्तते। वास्तु पुरुषाकृत्यैव एतावत् शयनं करोति। तस्य मुखम् अस्ति ईशान्यकोणे, तस्य पुच्छं वर्तते नैऋत्ये, तस्य नवसम्पाताः भवन्ति। नवसम्पाता यद् भवन्ति तद् हृदयं, नाभिः, स्तनः इत्यादि तत्र नवसम्पाताः यद् भवन्ति तानि भवन्ति तस्य शरीरस्य मर्मस्थलानि। तानि अपि मया अत्र उच्यन्ते। एक अनेन प्रकारेण अत्र वास्तुपुरुषस्य स्वरूपं यत् चयनित भूमि, यद् भूमि वयं चयनं कृतवन्तः तद् भूमि एतावत् वर्तते। अत्र 16 प्रकोष्ठ विशिष्ट एक गृहस्य निर्माणं कर्तुं वयम् इच्छामः। अस्मिन्नेव प्रकोष्ठे एतद् ईशान्यकोणः वर्तते। अस्मिन् ईशान्यकोणे ईशः तिष्ठति, भगवान् ईशः। अत्र पर्जन्यः, जयन्तः, इन्द्रः, सूर्यः, सत्यः, अंतरिक्षः, अनिलः, पूषा, वितथा, बृहत्क्षता, यम, गंधर्व, भृंगराज, मृगः, पितृ, दोवारिकः, सुग्रीवः, कुसुमदन्तः, वरुणः, असुरः, शोषः, पापयक्ष्मा, रोगः, नागः, मुख्यः, भल्लाटः, सोमः, भुजगः, अदिति, दिति। अनेन प्रकारेण 32 देवाः वास्तु यत् क्षेत्रं वर्तते तस्मिन् क्षेत्रस्य चतुर्षु पार्श्वेषु तिष्ठन्ति। भवन्तः अवगच्छन्ति न वा? अत्र यत् वास्तुक्षेत्रं विद्यते तस्मिन्नेव वास्तुक्षेत्रस्य चतुर्षु पार्श्वेषु 32 देवाः वसन्ति। तत् नवपाद विशिष्ट 1 2 3 4 5 6 7 8 9 एतत् नवपादः ब्रह्मस्य स्थानं वर्तते। तत् ब्रह्मस्थान रिक्तं स्थापयितुम् अत्र ग्रन्थकारः वदति। तत् ब्रह्मस्थानम्। तत्र भगवान् ब्रह्मा तिष्ठति। एतत् 81 पद वास्तुपद एव निर्माणं क्रियते।
अत्र अर्यमा तिष्ठति, अत्र विवस्वान् इत्युक्ते भगवान् सूर्यः विवस्वान्, पुनश्च अत्र मित्रः, अत्र पृथ्वीधरः। एते देवाः भगवत ब्रह्मदेवस्य चतुर्षु पार्श्वेषु तिष्ठन्ति। पुनश्च ऐशान्यकोणे एते देवाः आपवस्थः, इन्द्रः सावित्रः, इन्द्रः जयन्तः, पुनश्च रुद्रः रुद्रदासः। एते देवाः कोणेषु तिष्ठन्ति। अनेन प्रकारेण पञ्चचत्वारिंशत् देवाः वास्तुक्षेत्रे तिष्ठन्ति। अस्मिन्नेव वास्तुक्षेत्रे मर्मस्थलानि विद्यन्ते। यत् वास्तुपुरुषस्य शरीरं, यत् मया पुरुषशरीरं परिकल्पितम्, अत्र यत् रोगात् वायुपर्यन्तं भवति। मम चित्रं द्वारा अत्र मम पुस्तके एव एकम् अस्ति, भवन्तः पश्यन्तु। एतत् चित्रं पश्यन्ति वा भवन्तः सर्वे? हरि ओम्। हाँ मैम, दृश्यते। चित्रं पश्यन्ति वा? हाँ दृश्यते। दृश्यते उच्यताम्। अत्र अस्मिन् चित्रे मया उच्यते यत् मर्मस्थलानि, वास्तुपुरुषस्य मर्मस्थलानि यत् सम्पाताः भवन्ति, नवसम्पाताः यत् भवन्ति, तानि एव निर्माणम् एतावत् क्रियते एकस्मिन् वास्तुक्षेत्रे। यतोहि मम शरीरं स्वास्थ्यं सम्यक् नासीत्, तदर्थं मया अत्र यत् मोर जो इच्छा थिला जे एटाको बनेकी देखिबा पई सेटा हेई पालानी, तेणु मु आगामी जिनसरे एटाको आपणको विस्तृत भावे केतेबेले कहिबी जे कंप्यूटर द्वारा। तेणु मु चित्र द्वारा बुझेबाकू चेष्टा कली। यत मया चित्रेण या उच्यते यत् एकस्मिन् भूखण्डे यत् भूमि चयनं वयं कुर्मः, तस्मिन् भूमौ यत् वास्तुदेवाः कथं वसन्ति, एकाशीति पद वास्तु पद जत निर्माणं क्रियते, 32 देवाः तत्र चतुर्षु पार्श्वेषु तिष्ठन्ति, मध्ये ब्रह्मा तिष्ठति, अनन्तरं तस्य चतुर्षु पार्श्वेषु अर्यमा विवस्वान् रोगः मित्रः पृथ्वीधरः वसति, कोणे च आपवस्थः रुद्र रुद्रदासः सविता सावित्रः इत्यादि देवाः वसन्ति। अनेन प्रकारेण 45 देवाः एकस्मिन् वास्तुभूमौ सर्वे वसन्ति। परन्तु तत् चित्रं द्वारा मया यत् उच्यते तत् नवसम्पाताः भवन्ति। तत् ब्रह्मण यत् क्षेत्रं रजस्था अस्माकं शरीरे स्थलौ अस्माकं नाभि हृदयं निचाङ्गं वर्तते, तथैव वास्तुपुरुषस्य शरीरेऽपि विद्यते। वास्तुपुरुषस्य यत् शरीरं यत् वंशा अनुवंशा शिरा सिन्धयः अनुसन्धयः मर्मः उपमर्माणि सन्ति, तानि अशुभस्थलानि विद्यन्ते, तानि मर्मस्थलानि विद्यन्ते, तानि अशुभ वस्तूनि न स्थापयानि, अर्थात् तत्र अशुभ वस्तूनि कदापि न स्थापनीयम् इति भगवता विश्वकर्मणा निगदितं ब्रह्मणा निगदितं सर्वे वास्तुकाराः तत्र वदन्ति। तत्र मर्मस्थलानि विद्यन्ते वास्तुपुरुषस्य, तस्मिन्नेव क्षेत्रे सदा सर्वदा तस्थानं रिक्तं स्थापनीयम्। यत् मया उक्तम् अत्र एकस्मिन् क्षेत्रे कथं गृहस्य निर्माणं क्रियते, कस्य गृहस्य निर्माणं कस्मिन् क्षेत्रे एव निर्माणं क्रियते, मध्ये रिक्तं कथं स्थापनीयं क्रियते, 81 पदतम वास्तुक्षेत्रे देवानां निवासः कथं क्रियते, मर्मस्थलानां निर्माणं कथं वा क्रियते, एतत् सर्वं 81 पद चक्रे गृहस्य निर्माण क्षेत्रे समये प्रासाद निर्माण समये वा क्रियते। अत्र यदि किमपि जिज्ञासा वर्तते तर्हि यदि वदन्ति तर्हि अहं वदामि। अस्तु। अत्र जे सर्वे उपस्थिताः सन्ति, यदि तेषां कोऽपि प्रश्नः अस्ति तर्हि इदानीं ते प्रष्टुं पारयिष्यन्ति।
यदि काचित् जिज्ञासा वर्तते इदानीं भवन्तः पृच्छन्तु। अस्तु, अत्र मन्ये केषां कोऽपि प्रश्नः नास्ति, तर्हि अहम् इदानीं तथापि सामान्यतः भवान् अवगच्छति न वा इति मोहला महोदयानाम् अत्र निवेदनं वर्तते। भवान् अवगच्छति न वा? एकः यदि अवगच्छति तर्हि अवगच्छामि। नूनम् अहम् अवगच्छामि, यदि माने परन्तु यदि चित्रं स्पष्टं भवेत् तर्हि अति उत्तमं स्यात्, परन्तु तत्र फलके स्पष्टं न अभवत्। एकस्मिन् क्षणे पूर्णं चित्रम् आगामिनि दिने भविष्यति। आगामिनि दिने यतोहि अत्र समयः बहु न्यूनः भवति। सोमवासरतः शनिवासरं पर्यन्तं प्रत्येकदिनं 7 कक्षा वर्तते। तदर्थं समयः बहु न्यूनः स्यात्। अपि च स्वास्थ्यमपि समीचीनं नासीत्। तदर्थं प्रस्तुतम् अद्यापि रविवासरेपि विश्वविद्यालयं प्रति आगमनम् अभवत्, यतोहि सरस्वती पूजा आसीत्। भवतु तथा आगामिनि दिने यथा समयः भविष्यति चित्रं द्वारा एतत्तु अवगच्छामि, परन्तु अत्र कथनस्य अभिप्रायः एव वर्तते यत् वास्तुक्षेत्र वयं चिन्तनं चयनं कुर्मः, तस्मिन्नेव एकस्मिन् क्षेत्रे कथं देवाः वसन्ति, कत्र मध्ये के देवाः, बहिस्थाने के देवाः, अपि च कक्षाणां निर्माणं कथं भवति, मर्मस्थलानां कथं मर्मस्थानां त्यक्तव्यं भवति, एतत्तु परिचय सन्दर्भे मया प्रदत्तम्। आमाम्। मम एका जिज्ञासा वर्तते, वास्तुपुरुषस्य पूजा किं वयं भाद्रमासे कृष्णपक्षे शनिवासरे कर्तुं पारयामः वा, न कदा भवति? दिवसः वर्तते। तस्य जन्मदिवसः वर्तते। भवन्तः उक्तवन्तः भाद्रमासी कृष्णपक्षे शनिवासरे कृत्तिका नक्षत्रे वास्तुपुरुषस्य जन्म। तर्हि परन्तु अत्र माने पश्चिमबङ्गे वास्तुपूजा भवति कदाचित्, परन्तु अहं तु सम्यक्तया न जानामि कदा वास्तुपूजा वास्तुपुरुषस्य पूजा भवति, का तिथि वर्तते, निर्दिष्टा तिथि वर्तते वा? निर्दिष्टा तिथि न वर्तते। कर्तु यत् नूतन कार्यस्य भूमोपरि किमपि कार्यस्य आरम्भः यदि कर्तुम् इच्छति, तत् जलाश्रये भवतु, आवासीय भवतु अथवा देवालयस्य किमपि भवतु, यत् निर्माणकार्यं कर्तुम् इच्छति, गृहनिर्माणात् प्राक् तत्र वास्तुपूजनं भवति, एतत्तु अहं न ज्ञातुम् इच्छामि। परन्तु अत्र अहं पश्यामि, अत्र केचन मम जे प्रतिवेशिनः सन्ति, मध्ये मध्ये ते वास्तुपूजनं वा वास्तुपूजा इति कथयन्ति। कदा ते कुर्वन्ति अहं सम्यक् न जानामि। यदि काचित् निर्दिष्टा तिथि वा पक्ष अस्ति चेत् कथयन्तु। वस्तुतः वास्तुपुरुषस्य पूजनं सदा करणीयमेव ग्रन्थकाराणाम् अभिप्रायः, यतोहि सः गृह अधिष्ठातृदेवरूपेण पूजितः। गृहाधिष्ठातृ तथा भवन्तः भिन्ना भिन्न देवाः पूजयन्ति, तथैव वास्तुदेवस्य पूजनं तस्य यन्त्रमपि मिलति। तस्य जूपद्वारा प्राचीनकाले जूपद्वारा पूजनं क्रियते स्म। साम्प्रतिके समये तस्य यन्त्रं मिलति। तस्य गृहे पूजनस्थाने संस्थाप्य प्रतिदिनं पूजनं क्रियते। तथैव तस्य जन्मदिवसे अपि कर्तुं शक्यते। वस्तुतः वास्तुदेवस्य पूजनेन वास्तुदेवस्य आराधना यदि वयं कुर्मः, अस्माकं लाभः किं भवति, न गृहे सुखशान्ति अभिवृद्धिः भवति, वास्तुदोषः न्यूनः भवति। वास्तुदेवस्य पूजनं सदा करणीयं, न केवलम् एकस्मिन् दिने, सदा सर्वदा वास्तुदेवस्य पूजनं यथा अन्यदेवस्य भवति तथैव क्रियते इति अत्र वास्तुकाराणां मतं। परन्तु जनाः यथा भवान् पृष्टवन्तः गतसप्ताहे यथा चैना जनाः तत्र भिन्न भिन्न वस्तूनि स्थापयन्ति, पिरामिड् इत्यादयः, तदेव फेन्सुई इत्यादयः यत् सन्ति। परन्तु अस्माकं यत् प्राचीन आचार्यमयः अथवा विश्वकर्मणः एते आचार्याः एतस्मिन् विषये किमपि न निगदितः, तत्र किमपि न उक्तवन्तः तस्मिन् विषये।
ते वदन्ति वास्तुपुरुषस्य पूजनं करोतु। वास्तुदेवस्य मन्त्रे यत् ऋग्वेदे अथर्ववेदे यत् मन्त्राः सन्ति तेषु मन्त्रेषु पूजनं होमस्य कुर्वन्तु। अपि च तस्य यत् मर्मस्थलानि मया उक्तम् अद्य दिवसे स सम्पादाः भवन्ति नवसम्पादाः यत् भवन्ति तानि सदा शुभ वस्तूनि स्थापनीयानि, अशुभ तत्त्वानि तत्र न स्थापनीयानि, रिक्तं स्थापनीयानि, ब्रह्मस्थानं सदा रिक्त स्थापनीयानि एवं करणीयम् इति तेषाम् अभिमतं वर्तते। परन्तु ये अर्वाचीनाः सन्ति, आधुनिकाः ये सन्ति, तेषां बिजनेस् अभिवृद्धि कर्तुम् एते ते कुर्वन्ति, परन्तु तस्य विषये तस्मिन् विषये किमपि अस्माकं प्राचीन आचार्याणां ये भवन्ति अस्माकं प्राचीनाः अनन्तरं ये वराहमिहिरादयः आगतवन्तः ते कोऽपि अत्र केऽपि न उक्तवन्तः तत्र पूजनं तु सदा भवति। पुनश्च अपरः एकः प्रश्नः आगच्छति मनसि। भवन्तः उक्तवन्तः 16 प्रकोष्ठ विशिष्टं गृहस्य वास्तुचित्रम् अत्र भवन्तः प्रदर्शितवन्तः, परन्तु इदानीं जनाः फ्लाट् कल्चरे विश्वसन्ति, यथा 1 BHK 2 BHK 3 BHK इति तत्र बिल्डिंग मध्ये वा प्रकोष्ठे वा प्रासादे ते निवसन्ति। तत्र वास्तुशास्त्रस्य नियमम् अनुसृत्य ते कथं तत्र उषितुं पारयिष्यन्ति वा वसितुं पारयिष्यन्ति? तत्र तु वास्तुशास्त्रस्य नियमः सम्पूर्णतो न भविष्यति, यतोहि यत्र भूमि गृहस्वामिनः भवति, फ्लाट् केवलं ये फ्लाट् क्रेतारः सन्ति तेषां नाम्ना भवति, यत् भूमि यद् भवति गृहकर्तृनाम भवति। यत् तदर्थं यत् फ्लैट भवति तत् फ्लैट मध्ये यत् छदी केवल मिलती, केवल अस्माकं छदी मतलब छात जो ही मिलता है, छदी मिलती केवलम, अन्य तत्र किमपि नास्ति। तदर्थं केवलं वास्तु पूजन तस्मिन् गृहे कृत्वा अपि अस्माकं दोषानां यत् वास्तु दोषाः भवन्ति तत् न्यूनीकर्तुं वयं पारयामः। यदि वास्तु पूजनं केवलं कुर्मः, होम कुर्मः वास्तुस्पति मन्त्रेषु, तर्हि अस्माकं दोषोऽपि तत्र सर्वदा पूर्णतो न भवति। 16 कक्षा विशिष्टतो गृहस्य निर्माणम् एतस्य यत् वर्तते यत् गृहं तत् एकस्य मनुष्यस्य कृते भवति। एकः मनुष्यः तत्र कुत्र भोजनं करोति, कुत्र शयनं करोति, कुत्र मैथुनं करोति, कुत्र क्रन्दनं करोति, कुत्र पूजनं करोति, कुत्र दधिमन्थनं करोति, कुत्र आयुधस्थापनम् अस्त्रादि स्थापनं करोति, तस्य कृते एव विशिष्ट प्रकोष्ठ गृहं वर्तते। एतावत् प्राचीनकाले भवति स्म। राजा महाराजाणां ये राजा अथवा ये मन्त्रिणः ये सेनापतिनः ये सन्ति ते एव एतावत् निर्माणं कृत्वा वसन्ति स्म। परन्तु फ्लैट् मध्ये तु एतावत् सौविध्यं नास्ति। तदर्थं तेषां कृते एव नियमः अस्ति, तत् फ्लैट् भवत् कृते उचितम् अथवा अनुचितं तत् काकिनी आदिद्वारा तत्र द्रष्टव्यं वर्तते। यथा मया उक्तं गतसप्ताहे कि देशे महानगरे नगरे पुनः अपार्ट्मेंट मध्ये किम् उचितं मम रासौ मम नाम्नरासौ उचितं विचिन्त्य अनन्तरं तस्य गृहस्य निर्माणं तत्र करणीयम्। अत्र तथा वयं क्रेतुं शक्नुमः, परन्तु तस्य शुद्धिः भवतु, तस्य अनुकूलं फलम् आगच्छतु। तदर्थं किं करणीयं? तत्र वास्तु होम करणीयम्, वास्तु पूजनं करणीयं। प्रतिदिनं यन्त्रं संस्थाप्य यथा भिन्नदेवानां पूजनं क्रियते तथैव भगवतः वास्तुपुरुषस्य पूजनं क्रियते। वस्तुतः साक्षात् यजुर्वेदे वर्तते, भगवान् शिव एव वास्तुस्वरूपः वर्तते। नमो वास्तव्याय च वास्तुपाय च इति लिखितमस्ति। भगवान् शिव एव साक्षात् वास्तुपुरुषः वर्तते। विष्णु अत्र भगवान् विष्णु अपि साक्षात् वास्तुमयं वर्तते अपि अत्र रुद्रयामणे लिखितम् अस्ति। पुनश्च अत्र वराहमिहिरे लिखितं वास्तुज्ञान अथात प्रवाहनि, अर्थात् वास्तु स्वयं ब्रह्मणः मुखात् निगदितं। तद् भगवान् वास्तु साक्षात् ईश्वरस्य स्वरूपः वर्तते। तत्र चित्रणं भिन्न भिन्न रूपेण क्रियते। तस्य सम्पादस्थानानि त्यक्त्वा तत्र फ्लैट् भवतु अथवा यत्र कुत्रचित् भवतु, वास्तु यदि पूजनं कुर्मः, वास्तु अस्माकं पत्नी स्वरूप वर्तते, लक्ष्मी स्वरूप वर्तते, तथा अथर्ववेद उच्यते, तथैव उच्यते मानस्य पत्नी इव आशये, तथैव तस्य रक्षण करणीय, तस्य परिष्करणं करणीयं। वास्तु दोषः भविष्यति यदि वास्तु सर्वत्र यत्र कुत्रापि वयं किमपि स्थापनं कुर्मः तर्हि तत्र वास्तु दोषोऽपि आगच्छति। तदर्थं परिष्करणं करणीयम्।
परिष्कारं कृत्वा यदि तत्र होमपूजादि करिष्यामः तर्हि अस्माकं कृते सौविध्यं भवति, अनुकूलं फलम् आगच्छति, अस्माकम् अभिवृद्धिः अपि भविष्यति। आम्। अस्तु अस्तु तर्हि अद्य सरस्वती पूजा वर्तते इति हेतोः अत्र वयं पश्यामः बहवः माने अद्य अस्माकं ये छात्राः अत्र संयोजिताः भवन्ति मन्ये सरस्वती पूजावशात् ते सर्वे छात्राः अद्य अनुपस्थिताः सन्ति। अस्तु वयं पुनः आगामिनि काले भवतां विषयं पुनः शृणुमः। अस्तु यदि सरस्वती वन्दनां यदि आदेशः भवति तर्हि मम पक्षतः अपि अत्र प्रस्तुतं भविष्यति आचार्यवर्यः। हा चौधरी महोदयः भविष्यति। इदानीम् आचार्यः किं कथितवन्तः? वस्तुतः विषय बहु गंभीर विषय वर्तते। अद्य मया यत् उक्तं वास्तुपुरुषस्य अत्यन्त मर्म विषयं वर्तते। अत्र यत् मर्मस्थल महानि शिर संधि अनुसंधि तत् सार गर्भ विषय वर्तते। तत्तु सामान्येन ये जनाः शृण्वन्ति तेषां वास्तुज्ञानं यदि किञ्चित् भवति ते एव अवगच्छन्ति, अन्यथा अवगमनं कष्टमयं भवति। अनन्तरं वास्तु विषय बृहत् वर्तते, बहूनि तत्र विषयानि तत्त्वानि सन्ति। प्रत्येकं प्रकोष्ठं यत् मया अत्र 16 कक्षा विशिष्ट गृहस्य निर्माणं कृत्वा अत्र मया उक्तं तथैव प्रत्येकस्य प्रकोष्ठस्य निर्माणमपि कथं क्रियते तदपि वक्तुम् एक घण्टात्मक कालस्य आवश्यकता मन्यते। प्रत्येकस्य एकस्मिन् विषये केवल मर्मस्थलं किं वास्तुदोषः कथं भविष्यति, यदि मर्मस्थलेषु यदि वयं किमपि दोषपूर्ण विषयाः अथवा तत्र किमपि अनुचित यदि क्लेशचिन्तनं कुर्मः बहु कारणं बहूनि सन्ति। समस्या भवति यतोहि सांसारिक पारिवारिक जीवनम् अस्माकं तत् सुखानि सुखानि आगच्छन्ति। तस्य उद्वेगप्रकाशः न करणीयः इति वास्तुचार्याणाम् अभिमतं वर्तते।